नैव सुकितं विभुः अज्ञानेन आवितं ज्ञानं तेन मुह्यन्ति जन्तवाः ना दत्ते कस्यचित् पापं न चैव सुकितं विभुः अज्ञानेनावितं ज्ञानं तेन मुह्यन्ति जन्तवाः ना दत्ते कस्यचित् पापं न चैव सुकितं विभुः अज्ञानेनावितं ज्ञानं तेन मुह्यन्ति जन्तवाः ना दत्ते कस्यचित् पापं न चैव सुकितं विभुः अज्ञानेनावितं ज्ञानं तेन मुह्यन्ति जन्तवाः ना दत्ते कस्यचित् पापं न चैव सुकितं विभुः अज्ञानेनावितं ज्ञानं तेन मुह्यन्ति जन्तवाः ना दत्ते कस्यचित् पापं न चैव सुकितं विभुः अज्ञानेनावितं ज्ञानं तेन मुह्यन्ति जन्तवाः ना दत्ते कस्यचित् पापं न चैव सुकितं विभुः अज्ञानेनावितं ज्ञानं तेन मुह्यन्ति जन्तवाः ना दत्ते कस्यचित् पापं न चैव सुकितं विभुः अज्ञानेनावितं ज्ञानं तेन मुह्यन्ति जन्तवाः ना दत्ते कस्यचित् पापं न चैव सुकितं विभुः अज्ञानेनावितं ज्ञानं तेन मुह्यन्ति जन्तवाः ना दत्ते कस्यचित् पापं न चैव सुकितं विभुः अज्ञानेनावितं ज्ञानं तेन मुह्यन्ति जन्तवाः ना दत्ते कस्यचित् पापं न चैव सुकितं विभुः अज्ञानेनावितं ज्ञानं तेन मुह्यन्ति जन्तवाः ना दत्ते कस्यचित् पापं न चैव सुकितं विभुः अज्ञानेनावितं ज्ञानं तेन मुह्यन्ति जन्तवाः